श्रीदत्तात्रेय वज्रकवचम्। ऋषयो ऊचुः कथं संकल्पसिद्धिः स्यात् वेदव्यासकलौ युगे। धर्मार्थकाममोक्षाणां साधनं किमुदाहृतम्। व्यास उवाच शृण्वन्तु ऋषयः सर्वे शीघ्रं संकल्पसाधनम्। सकृदुच्चारमात्रेण भोगमोक्षप्रदायकम्। गौरीशृङ्गे हिमवतः कल्पवृक्षोपशोभिते। दीप्ते दिव्यमहारत्न हेममण्डपमध्यगम्। रत्नसिंहासनासीनं प्रसन्नं परमेश्वरं। मन्दस्मितमुखाम्भोजं शङ्करं प्राह पार्वती। श्रीदेव्युवाच देवदेव महादेव लोकशङ्कर शङ्कर। मन्त्रजालानि सर्वाणि यन्त्रजालानि कृत्स्नशः। तन्त्रजालान्यनेकानि मया त्वत्तः श्रुतानि वै। इदानीं द्रष्टुमिच्छामि विशेषेण महीतलम्। इत्युदीरितमाकर्ण्य पार्वत्या परमेश्वरः करेणामृज्य सन्तोषात् पार्वतीं प्रत्यभाषत। मयेदानीं त्वया सार्धं वृषमारुह्य गम्यते। इत्युक्त्वा वृषमारुह्य पार्वत्या सह शङ्करः ययौ भूमण्डलं द्रष्टुं गौर्याश्चित्राणि दर्शयन्। क्वचित् विन्ध्याचलप्रान्ते महारण्ये सुदुर्गमे। तत्र व्याहर्तुमायान्तं भिल्लं परशुधारिणं। वध्यमानं महाव्याघ्रं नखदंष्ट्राभिरावृतम्। अतीव चित्रचारित्र्यं वज्रकायसमायुतम्। अप्रयत्रमनायासम् अखिलं सुखमास्थितम्। पलायन्तं मृगं पश्चात् व्याघ्रो भीत्या पलायितः। एतदाश्चर्यमालोक्य पार्वती प्राह शङ्करम्। श्रीपार्वत्युवाच किमाश्चर्यं किमाश्चर्यम् अग्रे शम्भो निरीक्ष्यताम्। इत्युक्तः स ततः शम्भुः दृष्ट्वा प्राह पुराणवित्। श्रीशङ्कर उवाच गौरि वक्ष्यामि ते चित्रम् अवाङ्मानसगोचरम्। अदृष्टपूर्वमस्माभिः नास्ति किञ्चिन्न कुत्रचित्। मया सम्यक् समासेन वक्ष्यते शृणु पार्वती। अयं दूरश्रवा नाम भिल्लः परमधार्मिकः। समित्कुशप्रसूनानि कन्दमूलफलादिकम्। प्रत्यहं विपिनं गत्वा समादाय प्रयासतः। प्रिये पूर्वं मुनीन्द्रेभ्यः प्रयच्छति न वाञ्छति। तेऽपि तस्मिन्नपि दयां कुर्वते सर्वमौनिनः। दलादनो महायोगी वसन्नेव निजाश्रमे। कदाचिदस्मरत्सिद्धं दत्तात्रेयं दिगम्बरम्। दत्तात्रेयस्मर्तृगामी चेतिहासं परीक्षितुम्। तत्क्षणात् सोऽपि योगीन्द्रः दत्तात्रेयः समुत्थितः। तं दृष्ट्वाश्चर्यतोषाभ्यां दलादनमहामुनिः सम्पूज्याग्रे विषीदन्तं दत्तात्रेयमुवाच तम्। मयोपहूतः सम्प्राप्तः दत्तात्रेयमहामुने। स्मर्तृगामी त्वमित्येतत्
किं वदन्तीं परीक्षितुं मयाद्य संस्मृतोऽसि त्वम् अपराधं क्षमस्व मे। दत्तात्रेयो मुनिं प्राह मम प्रकृतिरीदृशी अभक्त्या वा सुभक्त्या वा यस्मरेन्मामनन्यधीः तदानीं तमुपागत्य ददामि तदभीप्सितम्। दत्तात्रेयो मुनिं प्राह दलादनमुनीश्वरम् यदिष्टं तद्वृणीष्व त्वं यत्प्राप्तोऽहं त्वया स्मृतः। दत्तात्रेयं मुनिः प्राह मया किमपि नोच्यते त्वच्चित्ते यत्स्थितं तन्मे प्रयच्छ मुनिपुङ्गव। श्रीदत्तात्रेय उवाच ममास्ति वज्रकवचं गृहाणेत्यवदन्मुनिं तथेत्यङ्गीकृतवते दलादमुनये मुनिः। स्ववज्रकवचं प्राह ऋषिच्छन्दः पुरःसरम् न्यासं ध्यानं फलं तत्र प्रयोजनमशेषतः। अस्य श्रीदत्तात्रेयवज्रकवचस्तोत्रमन्त्रस्य किरातरूपी महारुद्र ऋषिः अनुष्टुप्छन्दः श्रीदत्तात्रेयो देवता। द्रां बीजम् आं शक्तिः क्रौं कीलकम् ॐ आत्मने नमः। ॐ द्रीं मनसे नमः। ॐ आं द्रीं श्रीं सौः ॐ क्लां क्लीं क्लूं क्लैं क्लौं क्लः। श्रीदत्तात्रेयप्रसादसिद्ध्यर्थे जपे विनियोगः। ॐ द्रां अङ्गुष्ठाभ्यां नमः। ॐ द्रीं तर्जनीभ्यां नमः। ॐ द्रूं मध्यमाभ्यां नमः। ॐ द्रैं अनामिकाभ्यां नमः। ॐ द्रौं कनिष्ठिकाभ्यां नमः। ॐ द्रः करतलकरपृष्ठाभ्यां नमः। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुम्। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवः स्वरोमिति दिग्बन्धः। ध्यानम् जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये दत्तात्रेयाय योगीन्द्र चन्द्राय परमात्मने। कदा योगी कदा भोगी कदा नग्नः पिशाचवत् दत्तात्रेयो हरिः साक्षात् भुक्तिमुक्तिप्रदायकः। वाराणसीपुरस्नायी कोल्हापुरजपादरः माहुरीपुरभिक्षाशी सह्यशायी दिगम्बरः। इन्द्रनीलसमाकारः चन्द्रकान्तिसमद्युतिः वैडूर्यसदृशस्फूर्तिः चलत्किञ्चिज्जटाधरः। स्निग्धधावल्ययुक्ताक्षोऽत्यन्तनीलकनीनिकः भ्रूवक्षश्मश्रुनीलाङ्कः शशाङ्कसदृशाननः। हासनिर्जितनीहारः कण्ठनिर्जितकम्बुकः मांसलांसो दीर्घबाहुः पाणिनिर्जितपल्लवः। विशालपीनवक्षाश्च ताम्रपाणिर्दलोदरः। पृथुलश्रोणिललितः विशालजघनस्थलः। रम्भास्तम्भोपमानोरुर्जानुपूर्वैकजङ्घकः। गूढगुल्फः कूर्मपृष्ठः लसत्पादोपरिस्थलः।
रक्तारविन्दसदृशरमणीयपदाधरः चर्माम्बरधरो योगी स्मर्तृगामी क्षणे क्षणे ज्ञानोपदेशनिरतः विपद्धरणदीक्षितः सिद्धासनसमासीनः ऋजुकायो हसन्मुखः वामहस्तेन वरदः दक्षिणेनाभयङ्करः बालोन्मत्तपिशाचीभिः क्वचिद्युक्तः परीक्षितः त्यागी भोगी महायोगी नित्यानन्दो निरञ्जनः सर्वरूपी सर्वदाता सर्वगः सर्वकामदः भस्मोद्धूलितसर्वाङ्गः महापातकनाशनः भुक्तिप्रदो मुक्तिदाता जीवन्मुक्तो न संशयः एवं ध्यात्वानन्यचित्तः मद्वज्रकवचं पठेत् मामेव पश्यन् सर्वत्र समयासः सञ्चरेत् दिगम्बरं भस्मसुगन्धलेपनं चक्रं त्रिशूलं डमरुं गदायुधं पद्मासनं योगिमुनीन्द्रवन्दितं दत्तेति नाम स्मरणेन नित्यम् लं पृथिव्यात्मने गन्धं समर्पयामि हम आकाशात्मने पुष्पैः पूजयामि यं वायुवात्मने धूपमाघ्रापयामि रं वह्न्यात्मने दीपं दर्शयामि वं अमृतात्मने अमृतं महानैवेद्यं निवेदयामि संसर्वात्मने सर्वोपचारपूजां समर्पयामि ॐ द्रां ॐ द्रां ॐ द्रां ॐ द्रां ॐ द्रां ॐ दत्तात्रेयः शिरः पातु सहस्राब्जेषु संस्थितः भालं पात्वनसूयेयः चन्द्रमण्डलमध्यगः कूर्चं मनोमयः पातु हंक्षं द्विदलपद्मभूः ज्योतिरूपोक्षिणी पातु पातु शब्दात्मकश्रुती नासिकां पातु गन्धात्मा मुखं पातु रसात्मकः जिह्वां वेदात्मकः पातु दन्तोष्ठौ पातु धार्मिकः कपोलावत्रिभुः पातु पात्वशेषं ममात्मवित् स्वरात्मा षोडशाराब्जस्थितः स्वात्मावताद्गलम् स्कन्धौ चन्द्रानुजः पातु भुजौ पातु कृतादिभूः जतृणी शत्रुजित् पातु पातु वक्षस्थलं हरिः कादिठान्तद्वादशारपद्मगोमरुदात्मकः योगीश्वरेश्वरः पातु हृदयं हृदयस्थितः पार्श्वे हरिः पार्श्ववर्ती पातु पार्श्वस्थितस्मृतः हठयोगादियोगज्ञः कुक्षिं पातु कृपानिधिः डकारादिफकारान्तदशारसरसीरुहे नाभिस्थले वर्तमानो नाभिं वह्न्यात्मकोऽवतु वह्नितत्त्वमयो योगी रक्षतान्मणिपूरकम् कटिं कटिस्थब्रह्माण्डवासुदेवात्मकोऽवतु बकारादिलकारान्तषट्पत्राम्बुजबोधकः
जलतत्त्वमयो योगी स्वाधिष्ठानं ममावतु सिद्धासनसमासीन ऊरू सिद्धेश्वरोऽवतु वादिसान्तचतुष्पत्रसरोरुहनिबोधकः मूलाधारं महीरूपो रक्षताद्वीर्यनिग्रही पृष्ठं च सर्वतः पातु जानुन्यस्तकराम्बुजः जङ्घे पात्ववधूतेन्द्रः पात्वङ्घ्रीतीर्थपावनः सर्वाङ्गं पातु सर्वात्मा रोमाण्यवतु केशवः चर्माम्बरः पातु रक्तं भक्तिप्रियोऽवतु मांसं मांसकरः पातु मज्जां मज्जात्मकोऽवतु अस्थिनिस्थिरधीः पायान् मेधां वेधाः प्रपालयेत् शुक्रं सुखकरः पातु चित्तं पातु दृढाकृतिः मनोबुद्धिमहङ्कारं हृषीकेशात्मकोऽवतु कर्मेन्द्रियाणि पात्वीशः पातु ज्ञानेन्द्रियाण्यजः बन्धून् बन्धूत्तमः पायाच्छत्रुभ्यः पातु शत्रुजित् गृहारामधनक्षेत्रपुत्रादीन् शङ्करोऽवतु भार्यां प्रकृतिवत् पातु पश्वादीन् पातु शार्ङ्गभृत् प्राणान् पातु प्रधानज्ञो भक्ष्यादीन् पातु भास्करः सुखं चन्द्रात्मकः पातु दुःखात् पातु पुरान्तकः पशून् पशुपतिः पातु भूतिं भूतेश्वरो मम प्राच्यां विषहरः पातु पात्वग्नेय्यां मखात्मकः यां यां धर्मात्मकः पातु नैऋत्यां सर्ववैरिहृत् वराहः पातु वारुण्यां वायव्यां प्राणदोऽवतु कौबेर्यां धनदः पातु पात्वैशान्यां महागुरुः ऊर्ध्वं पातु महासिद्धः पात्वधस्ताज्जटाधरः रक्षाहीनं तु यत्स्थानं रक्षत्वादिमुनीश्वरः ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनघाय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामफलप्रदाय भवबन्धविमोचनाय आम् असाध्यसाधनाय ह्रीं विभूतिदाय क्रों साध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनस्संक्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषट् आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठः ठः स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नाय सम्पन्नाय स्वाहा पोषय पोषय चित्तं तोषय तोषय
दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय परमन्त्रयन्त्रतन्त्राणि छिन्धि छिन्धि ग्रहान् निवारय निवारय व्याधीन् नाशय नाशय दुःखं हर हर सर्वमन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय ॐ नमो योगिने महासिद्धिदाय स्वाहा। ॐ द्रां हृदयाय नमः। ॐ द्रीं शिरसे स्वाहा। ॐ द्रूं शिखायै वषट्। ॐ द्रैं कवचाय हुं। ॐ द्रौं नेत्रत्रयाय वौषट्। ॐ द्रः अस्त्राय फट्। ॐ भूर्भुवस्वरोमिति दिग्विमोकः। एतन्मे वज्रकवचं यः पठेत् शृणुयादपि। वज्रकायश्चिरञ्जीवी दत्तात्रेयोऽहमब्रुवम्। त्यागी भोगी महायोगी सुखदुःखविवर्जितः सर्वत्र सिद्धसङ्कल्पः जीवन्मुक्तोऽद्यवर्तते इत्युक्त्वान्तर्दधे योगी दत्तात्रेयो दिगम्बरः। दलादनोऽपि तज्जप्त्वा जीवन्मुक्तः स वर्तते। भिल्लो दूरश्रवा नाम तदानीं श्रुतवानिदम्। सकृच्छ्रवणमात्रेण वज्राङ्गो भवदप्यसौ। इत्येतद्वज्रकवचं दत्तात्रेयस्य योगिनः श्रुत्वा शेषं शम्भुमुखात् पुनरप्याह पार्वती। पार्वत्युवाच एतत्कवचमाहात्म्यं वद विस्तरतो मम। कुत्र केन कदा जाप्यं किं यज्जाप्यं कथं कथम्। उवाच शम्भुस्तत्सर्वं पार्वत्या विनयोदितम्। श्रीशिव उवाच शृणु पार्वति वक्ष्यामि समाहितमनाविलम्। धर्मार्थकाममोक्षाणाम् इदमेव परायणम्। हस्त्यश्वरथपादाति सर्वैश्वर्यप्रदायकम्। पुत्रमित्रकलत्रादि सर्वसन्तोषसाधनम्। वेदशास्त्रादिविद्यानां निधानं परमं हि तत्। सङ्गीतशास्त्रसाहित्य सत्कवित्वविधायकम्। बुद्धिविद्यास्मृतिप्रज्ञाम् अतिप्रौढिप्रदायकम्। सर्वसन्तोषकरणं सर्वदुःखनिवारणं। शत्रुसंहारकं शीघ्रं यशः कीर्तिविवर्धनम्। अष्टसङ्ख्यामहारोगाः सन्निपातास्त्रयोदश। षण्णवत्यक्षिरोगाश्च विंशतिर्मेहरोगकाः। अष्टादश तु कुष्ठानि गुल्मान्यष्टविधान्यपि। अशीतिर्वातरोगाश्च चत्वारिंशत्तु पैत्तिकाः। विंशतिश्लेष्मरोगाश्च क्षयचातुर्थिकादयः। मन्त्रयन्त्रकुयोगाद्याः कल्पतन्त्रादिनिर्मिताः। ब्रह्मराक्षसवेतालकूष्माण्डादिग्रहोद्भवाः। सङ्गजादेशकालस्थाः
तापत्रयसमुत्थिताः नवग्रहसमुद्भूताः महापातकसम्भवाः सर्वे रोगाः प्रणश्यन्ति सहस्रावर्तनात् ध्रुवम् आयुतावृत्तिमात्रेण वन्ध्या पुत्रवती भवेत् आयुतद्वितया वृत्त्या ह्यपमृत्युजयो भवेत् आयुतत्रितयाच्चैव खेचरत्वं प्रजायते सहस्रादयुतादर्वाक् सर्वकार्याणि साधयेत् लक्षावृत्त्या कार्यसिद्धिः भवत्येव न संशयः विषवृक्षस्य मूलेषु तिष्ठन् वै दक्षिणामुखः कुरुते मासमात्रेण वैरिणं विकलेन्द्रियम् औदुम्बरतरोर्मूले वृद्धिकामेन जाप्यते श्रीवृक्षमूले श्रीकामी तिन्त्रिणी शान्तिकर्मणि ओजस्कामोऽश्वत्थमूले स्त्रीकामः सहकारके ज्ञानार्थी तुलसीमूले गर्भगेः सुतार्थिभिः धनार्थिभिस्तु सुक्षेत्रे पशुकामैस्तु गोष्ठके देवालये सर्वकामैः तत्काले सर्वदर्शितम् नाभिमात्रजले स्थित्वा भानुमालोक्य यो जपेत् युद्धे वा शास्त्रवादे वा सहस्रेण जयो भवेत् कण्ठमात्रे जले स्थित्वा यो रात्रौ कवचं पठेत् ज्वरापस्मारकुष्ठादि तापज्वरनिवारणम् यत्र यत् स्यात् स्थिरं यद्यत् प्रसन्नं तन्निवर्तते तेन तत्र हि जप्तव्यं ततः सिद्धिर्भवेत् ध्रुवम् इत्युक्तवान् शिवो गौर्यै रहस्यं परमं शुभम् यः पठेद्वज्रकवचं दत्तात्रेयसमो भवेत् एवं शिवेन कथितं हिमवत्सुतायै प्रोक्तं दलादमुनये त्रिसुतेन पूर्वम् यः कोऽपि वज्रकवचं पठतीह लोके दत्तोपमश्चरति योगिवरश्चिरायुः इति श्रीरुद्रयामले हिमवत्खण्डे श्रीदत्तात्रेयवज्रकवचस्तोत्रं सम्पूर्णम्। ॐ सर्वं श्री दत्तात्रेयार्पणमस्तु।